श्रीगणपतिस्तोत्रम्। भो गणेश सुरश्रेष्ठ लंबोदरपरात्पर, हे रंभमंगलारंभ गजवक्त्रत्रिलोचन, मुक्तिद शुभद श्रीद श्रीधर स्मरणे रत, परमानंद परम ब्रह्म पार्वती नंदन स्वयं, सर्वत्र पूज्य सर्वेश जगत्पूज्य महामते, जगद्गुरो जगन्नाथ जगदीश नमोस्तुते, यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः, यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहं, परमाराधनेनैव कृष्णस्य परमात्मनः, पुण्यकेन व्रतेनैव यं प्राप्य पार्वती सती, तं नमामि सुरश्रेष्ठ सर्वश्रेष्ठं गरिष्ठकं, ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम्। इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधे विभुः, नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा, इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा, पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे, संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः, वसिष्ठपुत्रं लभते परं कृष्णपरायणं, यशस्विनं च विद्वांसं धनिनं चिरजीविनं, विघ्ननाशो भवेत् तस्य महैश्वर्यं यशोमलम्, इहैव च सुखं भक्त्या अन्ते याति हरेः पदम्। श्रीगणपत्यथर्वशीर्षं हरिः ॐ। नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं, ऋतं वच्मि सत्यं वच्मि, अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम्, अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवचोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात्, सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि, सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं कालत्रयातीतः, त्वं देहत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं, त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस् त्वमग्निस् त्वं वायुस् त्वं सूर्यस् त्वं चन्द्रमास् त्वं ब्रह्मभूर्भुवः सुरोम, गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम्, अनुस्वारः परतरः अर्धेन्दुलसितं, तारेण रुद्धम् एतत्तव मनुस्वरूपं, गकारः पूर्वरूपम् अकारो मध्यमरूपम्, अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम्, नादः सन्धानम् संहिता सन्धिः, सैषा गणेशविद्या गणकऋषिः
निच्चिद्गायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। भो गणेश सुरश्रेष्ठ लम्बोदर परात्पर हे रम्भमङ्गलारम्भ गजवक्त्र त्रिलोचन मुक्तिद शुभद श्रीद श्रीधर स्मरणे रत परमानन्द परं ब्रह्म पार्वतीनन्दन स्वयं सर्वत्र पूज्य सर्वेश जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोऽस्तु ते। यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहं। परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप्य पार्वती सती तं नमामि सुरश्रेष्ठ सर्वश्रेष्ठं गरिष्ठकं ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम्। इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधे विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः वसिष्ठपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत् तस्य महैश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरेः पदम्। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात् अवचोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि
त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सुरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छृद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। भो गणेश सुरश्रेष्ठ लंबोदर परात्पर हेरम्ब मंगलारंभ गजवक्त्र त्रिलोचन मुक्तिद शुभद श्रीद श्रीधर स्मरणे रत परमानंद परम ब्रह्म पार्वती नंदन स्वयं सर्वत्र पूज्य सर्वेश जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोस्तुते यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम् परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप्य पार्वती सती तं नमामि सुरश्रेष्ठ सर्वश्रेष्ठं गरिष्ठकं ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम् इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधे विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः वसिष्ठपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत् तस्य महैश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरेः पदम्। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि
अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवचोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस् त्वमग्निस् त्वं वायुस् त्वं सूर्यस् त्वं चन्द्रमास् त्वं ब्रह्मभूर्भुवः सुरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छृद्गायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। भो गणेश सुरश्रेष्ठ लम्बोदर परात्पर हे रम्भ मङ्गलारम्भ गजवक्त्र त्रिलोचन मुक्तिद शुभद श्रीद श्रीधर स्मरणे रत परमानन्द परं ब्रह्म पार्वती नन्दन स्वयं सर्वत्र पूज्य सर्वेश जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोऽस्तुते। यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम्। परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप्य पार्वती सती तं नमामि सुरश्रेष्ठ सर्वश्रेष्ठं गरिष्ठकं ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम्। इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधे विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठेन्नित्यं
जयं तस्य पदे पदे सङ्कल्पितं पठेद्यो हि वर्षमेकं सुसंयतः वसिष्ठपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत् तस्य महैश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरेः पदम्। हरिः ओम। नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात् अवचोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते। सर्वं जगदिदं त्वत्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः। त्वं कालत्रयातीतः। त्वं देहत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस् त्वमग्निस् त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास् त्वं ब्रह्मभूर्भुवः सुरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छृद्गायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। भो गणेश सुरश्रेष्ठ लम्बोदर परात्पर हे रम्भ मङ्गलारम्भ गजवक्त्र त्रिलोचन मुक्तिद शुभद श्रीद श्रीधर स्मरणे रत परमानन्द परं ब्रह्म पार्वतीनन्दन स्वयं सर्वत्र पूज्य सर्वेश जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोऽस्तु ते।
यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम् परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप्य पार्वती सती तं नमामि सुरश्रेष्ठ सर्वश्रेष्ठं गरिष्ठकं ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम् इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधे विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे सङ्कल्पितं पठेद्यो हि वर्षमेकं सुसंयतः वसिष्ठपुत्रं लभते परं कृष्णपरायणम् यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत् तस्य महैश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरेः पदम्। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवचोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सुरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छृद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ
प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। भो गणेश सुरश्रेष्ठ लंबोदर परात्पर हे रंभ मंगलारंभ गजवक्त्र त्रिलोचन मुक्तिद शुभद श्रीद श्रीधर स्मरणे रत परमानंद परम ब्रह्म पार्वती नंदन स्वयं सर्वत्र पूज्य सर्वेश जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोस्तुते यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम् परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप्य पार्वती सती तं नमामि सुरश्रेष्ठ सर्वश्रेष्ठं गरिष्ठकं ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम् इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधे विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः वसिष्ठपुत्रं लभते परं कृष्णपरायणम् यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत् तस्य महैश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरेः पदम्। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवचोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सुरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपं
अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छृद्गायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। भो गणेश सुरश्रेष्ठ लंबोदर परात्पर हे रंभ मंगलारंभ गजवक्त्र त्रिलोचन मुक्तिद शुभद श्रीद श्रीधर स्मरणे रत परमानंद परम ब्रह्म पार्वती नंदन स्वयं सर्वत्र पूज्य सर्वेश जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोस्तुते। यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम्। परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप्य पार्वती सती तं नमामि सुरश्रेष्ठ सर्वश्रेष्ठं गरिष्ठकं ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम्। इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधे विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः वसिष्ठपुत्रं लभते परं कृष्णपरायणम् यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत् तस्य महैश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरेः पदम्। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवचोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते
सर्वं जगदिदं त्वत्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं कालत्रयातीतः, त्वं देहत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा, त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्, त्वमग्निस्, त्वं वायुस्, त्वं सूर्यस्, त्वं चन्द्रमास्, त्वं ब्रह्म भूर्भुवः सुरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं। गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारश्चान्त्यरूपम्, बिन्दुरुत्तररूपम्, नादः सन्धानं, संहिता सन्धिः। सैषा गणेशविद्या गणकऋषिः निच्छृद्गायत्री छन्दः। श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं। रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं, रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं। भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्। आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये, नमो गणपतये, नमः प्रमथपतये। नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। भो गणेश सुरश्रेष्ठ लम्बोदर परात्पर। हे रम्भ मङ्गलारम्भ गजवक्त्र त्रिलोचन। मुक्तिद शुभद श्रीद श्रीधर स्मरणे रत। परमानन्द परं ब्रह्म पार्वती नन्दन स्वयं। सर्वत्र पूज्य सर्वेश जगत्पूज्य महामते। जगद्गुरो जगन्नाथ जगदीश नमोऽस्तु ते। यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः। यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम्। परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप्य पार्वती सती। तं नमामि सुरश्रेष्ठ सर्वश्रेष्ठं गरिष्ठकं। ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम्। इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधे विभुः। नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा। इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा। पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे। सङ्कल्पितं पठेद्यो हि वर्षमेकं सुसंयतः। वसिष्ठपुत्रं लभते परं कृष्णपरायणम्। यशस्विनं च विद्वांसं धनिनं चिरजीविनं। विघ्ननाशो भवेत् तस्य महैश्वर्यं यशोमलम्। इहैव च सुखं भक्त्या अन्ते याति हरेः पदम्। हरिः ॐ। नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि,
त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात् अवचोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सुरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छृद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। इति श्रीगणपत्यथर्वशीर्षं सम्पूर्णम्।